ृतीयम् अन्नपूर्णाष्टोत्तरम् ओम् अन्नपूर्णाय नमः ॐ शिवायै नमः ॐ देव्यै नमः ॐ भीमायै नमः ॐ पुष्ट्यै नमः ॐ सरस्वत्यै नमः ॐ सर्वज्ञायै नमः ॐ पार्वत्यै नमः ॐ दुर्गायै नमः ॐ शर्वाण्यै नमः ॐ शिववल्लभाय नमः ॐ वेदवेद्यायै नमः ॐ महाविद्यायै नमः ॐ विद्यादात्र्यै नमः ॐ विशारदायै नमः ॐ कुमार्यै नमः ॐ त्रिपुरायै नमः ॐ बालायै नमः ॐ लक्ष्म्यै नमः ॐ भयहारिण्यै नमः ॐ भवान्यै नमः ॐ विष्णुजनन्य नमः ॐ ब्रह्मादिजनञ्जय नमः ॐ गणेशजनन्य नमः ॐ शक्त्यै नमः ॐ कुमारजनन्य नमः ॐ शुभाय नमः ॐ भोगप्रदायै नमः ॐ भगवत्यै नमः ॐ भक्ताभीस्तप्रदायिन् नमः ॐ भवरोगहराय नमः ॐ भव्यायै नमः ॐ शुभ्राय नमः ॐ परममङ्गलायै नमः ॐ भवान्यै नमः ॐ चञ्चलाय नमः ॐ गौर्यै नमः ॐ चारुचन्द्रकलाधरायै नमः ॐ विशालाक्ष्यै नमः ॐ विश्वमतायै नमः ॐ विश्ववन्द्यायै नमः ॐ विलासिन्य नमः ॐ आर्यायै नमः ॐ कल्याणनिलयायै नमः ॐ रुद्राण्यै नमः ॐ कमलासनायै नमः ॐ शुभप्रदायै नमः ॐ शुभायै नमः ॐ अनन्तायै नमः ॐ मत्तपीनपयोधराजय नमः ॐ अम्बाजय नमः ॐ संहारमथञ्जय नमः ॐ मृडाञ्जय नमः ॐ सर्वमङ्गलायै नमः ॐ विष्णुसङ्गेलिताजय नमः ॐ सिद्धा नमः ॐ ब्रह्माण्यै नमः ॐ सुरसेवितायै नमः ॐ परमानन्ददायै नमः ॐ शान्त्यै नमः ॐ परमानन्दरूपिण्यै नमः ॐ परमानन्दजनन्य नमः ॐ परमानन्दप्रदायै नमः ॐ परोपकारनिरतायै नमः ॐ परमायै नमः ॐ भक्तवत्सलायै नमः ॐ पूर्णचन्द्राभवदनाय नमः ॐ पूर्णचन्द्रनिभां शुकायै नमः ॐ शुभलक्षणसम्पन्नाय नमः ॐ शुभानन्दगुणार्नवाय नमः ॐ शुभसौभाग्यनिलयायै नमः ॐ शुभदायै नमः ॐ रतिप्रियायै नमः ॐ चण्डिकायै नमः ॐ चण्डमदनायै नमः ॐ चण्डदर्पनिवारिण्यै नमः ॐ आर्ताण्डनयनायै नमः ॐ साध्र्यै नमः ॐ चन्द्राग्निनयनायै नमः ॐ सत्यै नमः ॐ पुण्डरीकहरायै नमः ॐ पूर्णायै नमः ॐ पुण्यदाय नमः ॐ पुण्यरूपिण्यै नमः ॐ मायातीतायै नमः ॐ श्रेष्ठमायायै नमः ॐ श्रेष्ठधर्मात्मवन्दिताय नमः ॐ असृष्ट्यै नमः ॐ सङ्गरहिताय नमः ॐ सृष्टिहेतुकवर्धिन्ये नमः ॐ वृषारूढाय नमः ॐ शूलहस्तायै नमः ॐ स्थितिसंहारकारिण्यै नमः ॐ मन्दस्मिताय नमः ॐ स्कन्दमातायै नमः ॐ शुद्धचित्तायै नमः ॐ मुनिस्तुतायै नमः ॐ महाभगवत्यै नमः ॐ दक्षायै नमः ॐ दक्षध्वरविनाशिन्यै नमः ॐ सर्वार्थदात्र्यै नमः ॐ सावित्र्यै नमः ॐ सदाशिवकुटुम्बिन्य नमः ॐ नित्यसुन्दरसर्वाङ्ग्यै नमः ॐ सच्चिदानन्दलक्षणाय नमः ॐ सर्वदेवतासम्पूज्याय नमः ॐ शङ्करप्रियवल्लभाय नमः ॐ सर्वधाराय नमः ॐ महासाध्व्यै नमः ॐ श्री अन्नपूर्णाय नमः इति अन्नपूर्ण अष्टोत्तरम् सम्पूर्णम्